आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। अहल्या द्रौपदी सीता तारा मंडोदरी तथा पंचकन्यां स्मरे नित्यं महापातकनाशनम्। अश्वत्थामो बलिव्यासः हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरञ्जीविनः। सुरभिर्वैष्णवीर्माता नित्यं विष्णुपदाश्रिता गोग्रासस्तु मया दत्तः सुरभिः प्रतिगृह्यताम्। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने। वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं हृष्णेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव।